ओम श्री गणेशाय नमः। अथ श्री गणपति अथर्वशीर्षम्। हरिः ओम। स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम गंगणपतये नमः। हरिः ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो अनलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृतगायत्री छन्दः। श्री गणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पः कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमः। ओम गणपतये नमः। इति गणपति अथर्वशीर्षम्।
ॐ श्री बुधाय नमः। अथ बुधग्रहस्तोत्रम् ध्यानम्। ॐ पीताम्बरः पीतवपुकिरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य धृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च। श्रीबुधाय नमः। अथ स्तोत्रम्। ॐ प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं। सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनः। उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधं। शिरीषपुष्पसङ्कासं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु। श्यामः शिरालश्च कलाविधिज्ञः कौतूहली कोमलवाग्मिलासी राजोधिको मध्यमरूपधृक्ष्यात् आताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुतः श्रीमन् माघधर्मासमुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्थः स्वर्णनाभः समन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णुप्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः। एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवर्ध्यतां याति बुधपीडा न जायते। ॐ श्रीबुधाय नमः। इति श्री बुधग्रहस्तोत्रम्। ॐ श्रीविनायकाय नमः। अथ श्री अष्टविनायकस्तोत्रम्। ॐ स्वस्ति श्रीगणनायको गजमुखो मोरेश्वरः सिद्धिदः बलालस्तु विनायकस्तथमढे चिन्तामणे स्थेवरे लेण्याद्रौ गिरिजात्मजः सुवरदो विघ्नेश्वरश्चोज्झरे ग्रामे राजणसंस्थितो गणपतिः कुर्यात् सदा मङ्गलम् कुर्यात् सदा मङ्गलम्। इति श्री अष्टविनायकस्तोत्रम्। अथ श्री गणपति अथर्वशीर्षम्। हरिः ओम। स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ गङ्गणपतये नमः। हरिः ओम। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः
त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृतगायत्री छन्दः श्री गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पः कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमः ॐ गं गणपतये नमः इति गणपति अथर्वशीर्षम् ॐ श्री बुधाय नमः अथ बुधग्रहस्तोत्रम् ध्यानम् ॐ पीताम्बरः पीतवपुकिरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य धृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च श्रीबुधाय नमः अथ स्तोत्रम् ॐ प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनः उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधं शिरीषपुष्पसङ्कासं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु श्यामः शिरालश्च कलाविधिज्ञः कौतूहली कोमलवाग्मिलासी राजोधिको मध्यमरूपधृक्ष्यात् आताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुतः श्रीमन्
मागधर्मासमुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्थः स्वर्णनाभः समन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णुप्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवर्ध्यतां याति बुधपीडा न जायते। ॐ श्री बुधाय नमः इति श्री बुधग्रहस्तोत्रम्। ॐ श्री विनायकाय नमः। अथ श्री अष्टविनायकस्तोत्रम्। ॐ स्वस्ति श्री गणनायको गजमुखो मोरेश्वरः सिद्धिदः बलालस्तु विनायकस्तथमढे चिन्तामणे स्थेवरे लेण्याद्रौ गिरिजात्मजः सुवरदो विघ्नेश्वरश्चोज्झरे ग्रामे राजणसंस्थितो गणपतिः कुर्यात् सदा मङ्गलम् कुर्यात् सदा मङ्गलम् इति श्री अष्टविनायकस्तोत्रम्। अथ श्री गणपति अथर्वशीर्षम्। हरिः ओम। स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ गङ्गणपतये नमः। हरिः ओम। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वमचिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम्
विन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृतगायत्री छन्दः श्री गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पः कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमः। ॐ गं गणपतये नमः इति गणपति अथर्वशीर्षम्। ॐ श्री बुधाय नमः। अथ बुधग्रहस्तोत्रम् ध्यानम्। ॐ पीताम्बरः पीतवपुकिरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य धृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च श्रीबुधाय नमः। अथ स्तोत्रम्। ॐ प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं। सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनः। उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधं। शिरीषपुष्पसङ्कासं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु। श्यामः शिरालश्च कलाविधिज्ञः कौतूहली कोमलवाग्मिलासी राजोधिको मध्यमरूपधृक्ष्यात् आताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुतः श्रीमन् माघधर्मासमुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्थः स्वर्णनाभः समन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णुप्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः। एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवर्ध्यतां याति बुधपीडा न जायते। ॐ श्री बुधाय नमः इति श्री बुधग्रहस्तोत्रम्। ॐ श्री विनायकाय नमः। अथ श्री अष्टविनायकस्तोत्रम्। ॐ स्वस्ति श्री गणनायको गजमुखो मोरेश्वरः सिद्धिदः बलालस्तु विनायकस्तथमढे चिन्तामणे स्थेवरे लेण्याद्रौ गिरिजात्मजः सुवरदो विघ्नेश्वरश्चोज्झरे ग्रामे राजणसंस्थितो गणपतिः
कुर्यात् सदा मङ्गलम् कुर्यात् सदा मङ्गलम् इति श्री अष्टविनायकस्तोत्रम्। अथ श्री गणपति अथर्वशीर्षम्। हरिः ओम। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ गङ्गणपतये नमः। हरिः ओम। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वमचिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृतगायत्री छन्दः। श्री गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पः कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमः।
ॐ गणपतये नमः इति गणपति अथर्वशीर्षम्। ॐ श्री बुधाय नमः। अथ बुधग्रहस्तोत्रम् ध्यानम्। ॐ पीताम्बरः पीतवपुकिरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य धृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च। श्रीबुधाय नमः। अथ स्तोत्रम्। ॐ प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं। सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनः। उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधं। शिरीषपुष्पसङ्कासं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु। श्यामः शिरालश्च कलाविधिज्ञः कौतूहली कोमलवाग्मिलासी राजोधिको मध्यमरूपधृक्ष्यात् आताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुतः श्रीमन् माघधर्मासमुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्थः स्वर्णनाभः समन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णुप्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः। एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवर्ध्यतां याति बुधपीडा न जायते। ॐ श्रीबुधाय नमः इति श्री बुधग्रहस्तोत्रम्। ॐ श्रीविनायकाय नमः। अथ श्री अष्टविनायकस्तोत्रम्। ॐ स्वस्ति श्रीगणनायको गजमुखो मोरेश्वरः सिद्धिदः बलालस्तु विनायकस्तथमढे चिन्तामणे स्थेवरे लेण्याद्रौ गिरिजात्मजः सुवरदो विघ्नेश्वरश्चोज्झरे ग्रामे राजणसंस्थितो गणपतिः कुर्यात् सदा मङ्गलम् कुर्यात् सदा मङ्गलम् इति श्री अष्टविनायकस्तोत्रम्। अथ श्री गणपति अथर्वशीर्षम्। हरिः ओम्। स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ गणपतये नमः। हरिः ओम्। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात्
अवाधरात्तात सर्वतो मां पाहि पाहि शमन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृतगायत्री छन्दः श्री गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पः कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमः ॐ गणपतये नमः इति गणपति अथर्वशीर्षम् ॐ श्री बुधाय नमः अथ बुधग्रहस्तोत्रम् ध्यानम् ॐ पीताम्बरः पीतवपुकिरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य धृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च श्रीबुधाय नमः अथ स्तोत्रम् ॐ प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनः उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधं शिरीषपुष्पसङ्कासं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु श्यामः शिरालश्च कलाविधिज्ञः कौतूहली कोमलवाग्मिलासी
राजोधिको मध्यमरूपधृक्ष्यात् आताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुतः श्रीमन् मागधर्मासमुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्थः स्वर्णनाभः समन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णुप्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवर्ध्यतां याति बुधपीडा न जायते। ॐ श्रीबुधाय नमः इति श्री बुधग्रहस्तोत्रम्। ॐ श्रीविनायकाय नमः। अथ श्री अष्टविनायकस्तोत्रम्। ॐ स्वस्ति श्रीगणनायको गजमुखो मोरेश्वरः सिद्धिदः बलालस्तु विनायकस्तथमढे चिन्तामणे स्थेवरे लेण्याद्रौ गिरिजात्मजः सुवरदो विघ्नेश्वरश्चोज्झरे ग्रामे राजणसंस्थितो गणपतिः कुर्यात् सदा मङ्गलम् कुर्यात् सदा मङ्गलम् इति श्री अष्टविनायकस्तोत्रम्। अथ श्री गणपति अथर्वशीर्षम्। हरिः ओम्। स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ गङ्गणपतये नमः। हरिः ओम्। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वमचिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्
एतत्तौ मनुस्वरूपं गकारः पूर्वरूपं अकारो मध्यमरूपं अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृतगायत्री छन्दः। श्री गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमः। ॐ गं गणपतये नमः इति गणपति अथर्वशीर्षम्।